मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकम्। प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकम्। प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः। सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकम्। प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकम्। प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः। सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकम्। प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकम्। प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः। सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकम्। प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। मार्कण्डेय उवाच। नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। नारायणं परब्रह्म सर्वकारणकारकम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमो पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः।